ओम नमो भगवते वैवस्वताय मृत्यवे ब्रह्मविद्याचार्याय नचिकेतसे च। ओम सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांतिः। सर्वेभ्यः नमस्कारः। वयं कठोपनिषदः अध्ययनं द्वितीयवल्याः अनुसन्धानं कुर्वन्तः स्मः। तत्र प्रायेण अन्तिमाः श्लोकाः एव एते। एतस्य अध्यात्मयोगस्य विषये वयं विचारं कुर्वन्तः स्मः। कः नाम अध्यात्मयोगः इति विषयेभ्यः प्रतिसंहृत्य चेतसः आत्मनि समाधानम् अध्यात्मयोगः इति। तत्र रमण भगवान् यदा अरुणाचलं दृष्टवान् तदा सः एव वदति एतद् विषये अचलमा खण्डेन् इति एक महापर्वतरूपेण दृष्टवान्। अनन्तरं प्रथमं दृष्टवान् इति उक्तवान्। अनन्तरं द्रष्टा कः इति यदा प्रश्नः उदितः तदा கண்டவன் எவன் என கருத்தினுள் நாட கண்டவன் இன்றிட நின்றது கண்டேன் इत्यपि सः वदति। द्रष्टा कः इति यदा अगाधतया पश्यति तदा अहं दृष्टवान् खण्डेन् इति अभिमानः न उदितः। खण्डनन् अहं दृष्टवान् इति वक्तुमपि अभिमानः न जागृतः। கண்டிலன் என்றிட கருத்தெழுமாறேன் अहं न दृष्टवान् इति अपि अभिमानस्य उदयः न जातः इति। अहं दृष्टवान् इत्यपि सः न उक्तवान्, अहं न दृष्टवान् इत्यपि सः वक्तुं न शक्तवान्। तादृशी एका दशा। तस्य एकम् उदाहरणं वदन्ति वेदान्ते। यदा काचित् पतिव्रता महिला, तां महिलां बहवः पुरुषाः स्थिताः, तेषु भवत्याः पतिः कः इति प्रश्ने कृते यदा एकमेकं पुरुषं दर्शयति तदा सा न न न इति वदति। यदा तस्याः पतिः दर्शितः भवति तदा सा किमपि उत्तरं विना मौनं मस्तकम् अवनतं कृत्वा तिष्ठति इति। तस्य सूचनां कां ददाति इत्युक्ते आम् इत्यपि सा न वदति, न इत्यपि सा न वदति। आम् इत्यस्य कथनं सा एवं करोति, आम् इति न वदति, मौनं सा तिष्ठति इति अत्र उदाहरणे दर्शयति। तादृशी एका स्थितिः एव ज्ञानिनः स्थितिः भवति। यदा एतम् आत्मानं सः पश्यति, आत्मानं स्वरूपं यदा सः जानाति तदा सः एवं अनुभवति। अतः दक्षिणामूर्तिस्तोत्रे एव सः वदति, भवान् मौनोपदेशमेव करोति चेत् वयं कथं भवन्तं वर्णयामः, कथं भवन्तं बोधयामः। अतः उत्तरमपि मौनेन एव भवति। तत् मौनमेव हृदये अवशिष्टमपि अस्ति। अतः उपासना मूर्तौ मनः यदा एकाग्रम् अभवत् तदा उपासकरूपेण तस्य स्वरूपस्य विज्ञातृरूपेण, विज्ञाता यः अस्ति, यः तत् जानाति, विज्ञातृरूपेण विद्यमानस्य स्वस्वरूपस्य विज्ञातारमरे केन विजानीयात् इति वदति उपनिषत्।
सर्वज्ञ रूपेण विद्यमानं स्वस्वरूपं प्रति चित्तस्य परावर्तन कार्यं गुरोः वा शास्त्रस्य वा ललितं भवति। एवं परावर्त्य मनसः तत्र अवस्थानमेव अध्यात्मयोगः। भगवान् बहुभ्यः किम् उपदिष्टवान्? मनः इत्युक्ते किम्? विचाराः चिन्तनानि एव मनः, चित्तवृत्तयः एव मनः। चित्तवृत्तिषु सर्वासु अपि मुख्या चित्तवृत्तिः, मूला चित्तवृत्तिः अहम् इति चित्तवृत्तिः। अहम् इति वृत्तौ उदितायामेव त्वं सः इति उदेति। अहम् नास्ति चेत् त्वं सः इति किमपि न भवति। अतः सर्वासु वृत्तिषु प्रवृत्तासु अपि एताः वृत्तयः कस्मै भवन्ति इति पश्यतु। कोऽपि विचारः भवतु, जागरूकतया एते विचाराः कस्मै इति पृष्टे मह्यम् इति उत्तरम् आगच्छति। अहं कः इति विचारः अन्तः आरब्धः चेत् अहम् इति यस्मात् हृदयस्थानात् उद्भवति तत् तत्रैव लयं प्राप्नोति। प्राणाः अपि तत्रैव जायन्ते। वस्तुतः प्राणाः मनश्च एकस्मिन्नेव सोर्स् मध्ये उदेति, एकस्मिन् सोर्स् मध्ये एव लयमपि प्राप्नोति। अतः मनसः लयसमये प्राणानामपि लयः। समाधिस्थितौ प्राणानामपि निश्चलता हृदये भवति। मनसः उद्भवस्थाने प्राणाः उत्पद्यन्ते, मनसः लयस्थाने एव प्राणाः अपि विलयं प्राप्नुवन्ति। अहं वृत्तिः प्राणश्च एकस्मादेव स्थानात् उदितः, एकस्मिन्नेव मूलस्थाने लयं प्राप्नुतः। एतद् उभयमपि एवमेव। सुषुप्तौ मात्रं मनः लीनं भवति चेदपि प्राणाः कार्यं कुर्वन्ति। कैङ्कर्यजनः यथा करोति तथा। समाधिस्थितौ मनः लये प्राणाः अपि लयं प्राप्नुवन्ति। अतः अहम् इति वृत्तिः यत्र उदेति इति तत् तस्मिन् हृदयस्थाने लयं प्राप्नोति। तदा तत्र स्वरूपं स्वयं स्वप्रकाशरूपेण तत्र प्रकाशते। तदेव वदति ऊनार् उडल् एतत् शरीरमेव अहम् इति विचारं त्यक्त्वा नान् यार् इडं ஏதென்று अहम् इति किम्, एतत् अहम् एतत् कुतः आगच्छति इति तत् पल्सेशन्, तां स्फूर्तिं, तत् स्पन्दनं गृहीत्वा तदा वयं तिष्ठामः। तदा तत् हृदये लयं प्राप्नोति। तस्मिन् प्रलयस्थाने स्वरूपम् अहम् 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 इति प्रकाशते। तत् स्वरूप प्रकाशं प्राप्यापि मनः यदा बहिर्गच्छति तस्मिन् अनस्तमय संविधि कल्पितस्य व्योमादि सर्वजगतः प्रददाति सत्ताम्। अनस्तमय संविद्रूपेण विद्यमानस्य चैतन्यस्य दर्शन समये तत् चैतन्यं तु अभिमानः इव न, तत् अनस्तमय संवित् इत्येव वदति। तत्र क्षणं यावत् निष्ठा भवति चेदपि अथवा तत्र श्रद्धायाः गमनसमये गुरोः वा शास्त्रस्य वा एतदेव भवतः स्वरूपं तत्त्वमसि तत्र अविचलितो भव इति यदा उपदिशति तदा एषः सोहमस्मि इति अभिमानं करोति। सः अभिमानः एव साक्षात्कारः। एषापि एका प्रक्रिया, वेदान्तशास्त्र प्रक्रिया ईदृशी अस्ति। सः अभिमानः अपि एक एनर्जी एव खलु। सः अभिमानः शरीरस्थदशायां मनोदशायां तस्य अभिमानः इति नाम। स एव अभिमानः यदा निस्सीम अखण्ड व्योम्नि
यदा सञ्जातः भवति तदा तस्य अभिमानस्य सीमा यदा गता भवति तदा விண்ணிறைந்து மண்ணிறைந்து மிக்காய் விளங்கொழியாய் எண்ணிறைந்து எல்லையிலாதானே इति यदा वदति त्रिवाचके तदा तस्य सीमा एतदेव सूचयति तद् एवम् आकाशरूपेण सीमारहितरूपेण विद्यमानं स्वस्वरूपमेव अहम् इति प्रतीतिः तस्य भवति इति अस्मिन् श्लोके वदति। इदानीम् अग्रिमश्लोक 18 श्लोकं वयं पश्यामः। एतस्य स्वरूपं कीदृशम् अस्ति, यद् आत्मस्वरूपम् अस्ति तस्य आत्मस्वरूपस्य वर्णनं स करोति। न जायते म्रियते वा विपश्चित् नायं कुतश्चिन्न बभूव कश्चित् अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे। न जायते म्रियते वा विपश्चित्। गीतायां न जायते म्रियते वा कदाचित् इति अस्ति। उपनिषदि एवं मन्त्ररूपेण अस्ति, न जायते म्रियते वा विपश्चित्। एतत् स्वीकृत्य एव गीतायां भगवान् कोट् करोति। तत्र कुतश्चित् इति आगच्छति, विपश्चित् इति अत्र अस्ति। विपश्चित् इत्युक्ते ज्ञानस्वरूपम् इति अर्थः। न जायते उत्पत्तिः नास्ति, उत्पत्तियुक्तानामेव विनाशः अस्ति। एतस्य उत्पत्तिः नास्ति, सः नित्यनिरन्तरं विद्यमानः इत्यतः तस्य विनाशः अपि नास्ति। नायं कुतश्चित् न बभूव कश्चित् अजो नित्यः। एतस्य स्वरूपं किम् अस्ति इति अजम् अस्ति, नित्यम् अस्ति, शाश्वतम् अस्ति, पुराणम् अस्ति, अतीव पुरातनम् अस्ति। न हन्यते हन्यमाने शरीरे। शरीरे हन्यमानेपि, शरीरं हतं चेदपि तस्मिन् विद्यमानम् एतत् चैतन्य स्वरूपं न हन्यते इति अस्मिन् श्लोके वदति। न जायते म्रियते वा विपश्चित् नायं कुतश्चिन्न बभूव कश्चित् अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे। हन्ता चेन्मन्यते हन्तुं हतश्चेन् मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते इति अग्रिमः 19 श्लोकः। हन्ता चेन् मन्यते हन्तुं हतश्चेन् मन्यते हतम् उभौ तौ न विजानीतः नायं हन्ति न हन्यते। एते सर्वे गीता श्लोकाः एव। एतम् आत्मानं मारयितुं न शक्नोति, एतस्य नाशः नास्ति, जनन मरणं विना विद्यमानं पूर्णवस्तु इति अत्र वदति। अग्रिमश्लोकः 20तमः श्लोकः। अणोरणीयान् महतो महीयान् आत्मास्य जन्तोर्निहितो गुहायां तम अक्रतुः पश्यति वीतशोको धातु प्रसादान् महिमानम् आत्मनः। अणोरणीयान् महतो महीयान् आत्मा अस्य जन्तोः निहितः गुहायां तम् अक्रतुः पश्यति वीतशोकः धातु प्रसादात् महिमानम् आत्मनः। अन्यत्र महिमानम् ईशम् इति अस्ति, अत्र महिमानम् आत्मनः इति कठोपनिषदि अस्ति। एषः अस्य आत्मनः महिमानं पश्यति। कथं पश्यति? अणोरणीयान्, अणोः अपेक्षया सूक्ष्मात् अणीयान्, महतो महीयान्, महतः वस्तुनः अपेक्षया महत्, अणुतरस्य वस्तुनः अपेक्षया अणु, तादृशेन आत्मना नित्येन
तदात्मना विनिर्मुक्तम् असत् सम्पद्यते इति भाष्ये लिखति। आत्मा नास्ति चेत् एतत् सर्वमपि असत् भवति। आत्मा सत्स्वरूपः अस्ति इत्यतः सर्वनामरूपवस्तु उपाधिकत्वात् इति भाष्ये लिखति। सर्वनाम रूप उपाधीनाम् आश्रयरूपेण अधिष्ठानरूपेण विद्यमानं सद्वस्तु तत् स्वरूपं सर्वेषां हृदये गुहायाम् आत्मास्य जन्तोर्निहितो गुहायां हृदये स्थितः निहितः प्रकाशते। हृदये तदात्मवस्तु प्रकाशते। तम् आत्मानं दर्शन श्रवण मनन विज्ञान लिंगम इति भाष्ये लिखति। एकस्य नेत्रं पश्यति चेत् कः तस्य अन्तस्तात् पश्यति? कोऽपि शृणोति। कः तस्य अन्तस्तात् शृणोति इति विचारं कुर्मः चेत् दक्षिणामूर्तिस्तोत्रे शङ्कराचार्यः एतस्य एक वर्णनं करोति। नानाच्छिद्र घटोतर स्थित महादीप प्रभाभास्वरं ज्ञानं यस्य तु चक्षुरादिकरण द्वारा बहिस्पन्दते इति एकं घटं स्वीकृत्य तत्र अन्तः एकं दीपं स्थापयित्वा घटे रन्ध्रान् कुर्मः चेत् तेभ्यः सर्वेभ्यः रन्ध्रेभ्यः अपि प्रकाशः दृश्यते इति तस्मिन् श्लोके नानाच्छिद्र घटोदर स्थित महादीप प्रभाभास्वरम्। अन्यत्र सः एतदेक लेबोरेटरी इव दर्शयति। प्रबोध सुधाकरः इति ग्रन्थे सः वदति गाढध्वान्त गृहान्तर क्षितितले दीपं निधायोज्वलम् एक अंधकारमय प्रकोष्ठः। तस्मिन् प्रकोष्ठे गाढध्वान्त ध्वान्त इत्युक्ते अन्धकारः। गाढः अस्ति अन्धकारः। प्रकोष्ठे एकं दीपं प्रज्वाल्य प्रथमम् एकं दीपं प्रज्वालयतु। अनन्तरं पञ्चछिद्रम् अधोमुखं च कलशं तस्योपरि स्थापयेत्। तस्य उपरि पञ्चछिद्रयुक्तम् अधोमुखम् एकं कलशम् एवम् ऊर्ध्वमुख कलशः तं कलशम् अधोमुखं कृत्वा तस्य दीपस्य उपरि एक कल्पनां करोति। तदा तैः पञ्चद्वारैः अपि किरणाः यदा बहिरागच्छन्ति तदा सः वदति एकस्य किरणस्य पुरतः वीणां स्थापयति, अन्य किरणस्य पुरतः आमलकं, तृतीय किरणस्य पुरतः कस्तूरी, चतुर्थ किरणस्य पुरतः करव्यजनं, पंचम किरणस्य पुरतः एकं रत्नम् इति पञ्चवस्तूनि स्थापयतु इति। एतानि पञ्च अपि पञ्चभूतानां रेप्रेसेंटेटिव् सन्ति। वीणा श्रोत्रेन्द्रियस्य, शब्दः, आमलकं रुचिः, आमलकम् इत्युक्ते जानीमः नेल्लिकाय्, कस्तूरी गन्धः, करव्यजनं वायुः स्पर्शः, रत्नं चक्षुः प्रकाशः। एवं पञ्चवस्तूनि, एवं रूपरस गन्ध स्पर्श शब्दाः इति न्यायशास्त्रे यद् वदति ते सर्वे प्रदर्शिताः। एवम् अन्धकारमये प्रकोष्ठे पश्यति चेत् पञ्चकिरणाः पञ्चविषयाः च सन्ति। एतेषां सर्वेषाम् आधाररूपेण विद्यमानं किं? तस्य घटस्य अन्तः विद्यमानः सः एकः दीपः। एवम् अन्तः विद्यमानः चित् स्वरूपेण अहम् इति अभिमानस्य अधिष्ठान रूपेण विद्यमानं तत् चैतन्य ज्योतिरेव नेत्रस्य रूपशक्त्या प्रकाशते, कर्णयोः शब्दरूपेण प्रकाशते, नासिकायाः गन्धरूपेण प्रकाशते, जिह्वायाः रुचिरूपेण प्रकाशते, त्वचः स्पर्शरूपेण प्रकाशते। रूपरस गन्ध स्पर्श शब्दानां मूलरूपेण विद्यमानं तत् ज्योतिः अन्तः चैतन्यमात्रतया चिन्मात्रतया प्रकाशमानम् अस्ति। तम् आत्मानं भाष्ये वदति यद्यपि दृष्ट्यादीनि न अनुमाने लिंगानि धूमादिरिव वन्यादेः तथापि अहमस्मि द्रष्टा श्रोता इत्येवं जीवः
आत्मानं प्रत्यभिजानाति इत्यर्थे लिंगानि इति उपचर्यन्ते। एतत् लिंगम् इति कथं वदति इत्युक्ते अन्तः भूत्वा अहमेव पश्यामि, अहमेव शृणोमि, अहमेव जिघ्रामि, अहमेव रुचिं करोमि, अहमेव स्पृशामि, अहमेव अस्मि इत्यतः लिंगम्। लिंगम् इत्युक्ते कः अर्थः? सूचकम् इति अर्थः। यत् सूचयति तत् लिंगम्, इंडिकेटर इति अर्थः। सूचयति सः। किं सूचयति? वस्तुतया दृष्ट्यादयः सर्वदा प्रत्यक्ष प्रमाणाय एव उपकारकाः भवन्ति। इंद्रियार्थ सन्निकर्षजन्यं ज्ञानं प्रत्यक्षम् इति न्यायशास्त्रे वदन्ति। अत्र च अहम् अस्मि इति जीवः आत्मानं प्रत्यभिजानाति इत्यर्थे लिंगम् इति औपचारिकः प्रयोगः। अहमेव पश्यामि, अहमेव शृणोमि इत्यादि उच्यते इत्यतः लिंगम्। लिंगं भिन्नं, लिंगी भिन्नः। लिंगं लिंगिनं सूचयति। शिवलिंगम् अस्ति, शिवलिंगं शिवमेव सूचयति। सा शिला लिंगम्, शिवः तु लिंगी। तत् अलौकिकं वस्तु इंडिकेट करोति इत्यतः लिंगम् इति नाम। तम् आत्मानम् अक्रतुः पश्यति। दृष्टा दृष्ट बाह्य विषयेभ्यः उपरत बुद्धिः अक्रतुः। अक्रतुः इत्युक्ते दृष्ट विषयेषु तथा स्वर्गादिषु अदृष्ट विषयेषु अस्माकं मनः सर्वदा वयं प्रवर्तयामः। अत्रैव भूत्वा तत्र गम्यते चेत् किमपि सुखेन प्राप्येत इति वयं चिन्तयामः। एतेभ्यः सर्वेभ्यः अपि दृष्टादृष्ट विषयेभ्यः मनसः उपरमणं कृत्वा स्वस्य अन्तः अध्यात्मयोगस्य अभ्यासकर्ता साधकः यः पश्यति सः अक्रतुः। अत्र श्लोके वदति अक्रतु। अहम् एकैकस्य पदस्यापि अर्थमपि वदामि, किञ्चित् तस्य विशदीकरणमपि करोमि। अतः अन्ततो गत्वा वयम् अर्थं यदा गृह्णीमः सावधानतया श्रुत्वा समग्रतया वयम् अर्थग्रहणं कर्तुं शक्नुमः। यदा पश्यः पश्यते इति वदति। यदा पश्यः पश्यते रुक्मवर्णं, किं पश्यति? सः तज्ज्योतिः पश्यति। कर्तारमीशं पुरुषं ब्रह्मयोनिं, सर्वस्य मूलकर्तारं परमपुरुषं यदा पश्यति तदा विद्वान् पुण्यपापे विधूय निरञ्जनः परमं साम्यमुपैति। पुण्यपापे विधूय निरञ्जनः भूत्वा निष्कलङ्कः भूत्वा परमं साम्यम् उपैति। परमेश्वरेण सह लयं प्राप्नोति। स्वयमेव परमेश्वर स्वरूपः भवति सः। अतः तादृशेभ्यः बाह्य विषयेभ्यः मनसः परावर्तनं कृत्वा भाष्ये वदति ता मन आदीनि करणानि धातवः धातु प्रसादात् इति मुण्डकोपनिषदि अपि अस्ति, अत्रापि अस्ति। एवं महानारायण उपनिषदि अपि अस्ति। एकत्र भगवत्पादाः धातु प्रसादात् महिमानम् आत्मनः अस्मिन् श्लोके धातु प्रसादात् इत्यस्य अर्थम् एवं वर्णयन्ति ईश्वर प्रसादात्। धातुः इत्युक्ते ईश्वरस्य। किन्तु अत्र किं वदति इत्युक्ते मनः इन्द्रियाणि सर्वाणि अपि धातवः एव। एते धातवः निर्मलाः शुद्धाः स्युः तेषां प्रसादेन तेषां प्रसादात् आत्मनः महिमानं कर्मनिमित्त बुद्धिक्षयरहितं पश्यन्ति। आत्मनः महिमानं सः पश्यति। आत्मनः महिमा कः इत्युक्ते कर्मणा नो वर्धते नो कनीयान्, यदेव आत्मनः वैशिष्ट्यं। सः एव तस्य महिमा। शरीरस्य कर्मणा वा मनसः विचारैः, मनः इत्युक्ते तद् इन्द्रियाणि स्थूल शरीर विषयभूतानि, मनः तु सूक्ष्म शरीरस्य खलु। अतः तस्य विचारैः वा तृतीयमेकं शरीरं वदन्ति कारणशरीरं। कारणशरीरे विद्यमानैः मूर्छा अविद्या
निद्रा समाधिः इत्यादिभिः भावैः वा किञ्चिदपि एतस्य आत्मनः न्यूनम् अधिकं वा न भवति। एवं एष आत्मा न्यूनाधिकरूपेण विकारं वा अप्राप्नुवत् विद्यमानं तत् अव्ययरूपेण विद्यमानं चैतन्यं वस्तु स्वस्मिन् सः कथं पश्यति इत्युक्ते अयमहमस्मि इति साक्षात् विजानाति। अस्यैव साक्षात्कारः इति नाम आत्मसाक्षात्कारः इत्यस्य प्रक्रिया प्रोसेस् एतदेव। कथं सः जानाति? एतादृशरीत्या आत्मानं दृष्ट्वा अयमहमस्मि इति अन्तः चित्तवृत्तिरहिततया अहंबोध अनुद्भूततया शरीरं विना मनः विना सुषुप्तौ या सत्ता अस्ति तां सत्तां समाधिस्थितौ स्वहृदये सत्तारूपेण सत्तामात्रतया यदा पश्यति तदा तस्यां सत्तायां तस्य प्रत्यभिज्ञा भवति। तस्मिन् अस्तित्वे तस्य प्रत्यभिज्ञा भवति। तस्मिन् बोधे तस्य प्रत्यभिज्ञा भवति। प्रत्यभिज्ञायाः स्वरूपं किम् इति पृच्छति चेत् अयमहमस्मि तदेव अहम्। एतत् शरीरम् अहं न, मनः अहं न, बुद्धिः अहं न, एषः अहङ्कारः अहं न। शङ्करः वदति मनोबुद्ध्यहङ्कार चित्तानि नाहम्। एषः सः इति जीवः अस्मिन् लोके यः व्यवहरति सः जीवः अहं न। एतस्य सर्वस्य अपि अधिष्ठानरूपेण विद्यमानाः सुषुप्तौ अपि विद्यमाना या सत्ता अस्ति तां सत्तां वयं सुषुप्तौ साक्षात्कर्तुं न शक्नुमः, द्रष्टुं न शक्नुमः। यतः सुषुप्तिः सर्वदा पास्ट् एव। कदापि सुषुप्तिः वर्तमानकाले नास्ति। सुषुप्तिः वर्तमानकाले अस्ति चेत् तस्य सुषुप्तिः इति नाम न भवति। सा समाधिः एव। सुषुप्तिः सर्वदा ह्यः एव, ह्यः रात्रौ अथवा चिन्तयतु इतः काभ्यश्चित् घण्टाभ्यः पूर्वमेव। इदानीं दर्शनम् इति सुषुप्तौ असाध्यं कार्यम् इत्यतः जाग्रदवस्थायाम् इत्युक्ते इदानीन्तनावस्था जाग्रदवस्था, किञ्चित् कालं पूर्वतन अवस्था सुषुप्ति अवस्था। अतः जाग्रदवस्थायामेव सुषुप्तिः इव तस्य अधिष्ठानस्य दर्शनं ज्ञानसमाधिः इति वदामः। अतः तस्याम् अवस्थायां यद् शिष्यते, यः शेषः अस्ति तस्य शिवस्य तदेव अहम् इति प्रत्यभिज्ञा। एक उत्तमं पदं तमिळ् भाषायां वदति प्रत्यभिज्ञा इत्यस्य तेर्ந்து இருத்தல் प्रत्यभिज्ञा। तदेव अहम् इति चयनं कृत्वा तत्रैव अवस्थानं प्रत्यभिज्ञा। अयमहमस्मि इति यः अस्ति सः अहमेव, एतद् वस्तु एव मम स्वरूपम् इति शुद्धेन प्रज्ञावैभवेन जायमानः एषः अभिमानः अस्ति खलु, तस्य अभिमानस्य साक्षात्कारः इति नाम वयं वदामः। वस्तुतः सः अभिमानः अपि अपेक्षितः एव। ईश्वरेण दत्ताः सर्वेपि विषयाः अस्मासु वेस्ट् न भवन्ति। ब्रह्मणि अभिमानः करणीयः। वयं सामान्यतया शरीरे अभिमानं कुर्मः, मनसि अभिमानं कुर्मः, लघु लघु विषयेषु अभिमानं कुर्मः। कुत्र अभिमानः करणीयः? अखण्ड निस्सीम वस्तुनि अभिमानः करणीयः। निस्सीम महिम्नि एषः अभिमानः यदा प्रतिष्ठितः भवति तदा अयमहमस्मि इति अभिमान समये साक्षात् विजानाति। यत् साक्षात् अपरोक्षात् ब्रह्म। ब्रह्म इत्युक्ते किम्? उपनिषद् वदति यद् साक्षात् अस्ति अपरोक्षम् अस्ति इत्युक्ते अपरोक्षं सामान्यतया प्रत्यक्षं वयं जानीमः, परोक्षं
वयं जानीमः। अपरोक्षम् इति वेदान्ते वदति। अपरोक्ष अनुभूतिः इति ग्रन्थः अपि अस्ति। एतत् प्रत्यक्षमपि न परोक्षमपि न अपरोक्षम्। अपरोक्षं नाम यद् ज्ञातुम् अस्माकम् इन्द्रियाणामपि अपेक्षा नास्ति, यस्य ज्ञानाय इन्द्रियाणां मनसः चित्तवृत्तीनाम् अभिमानस्य अहङ्कारस्यापि साहाय्यं नापेक्षितं तत् वस्तु वदामः अपरोक्षम् इति। इम्मीडियेट् इति अर्थः। कदाचित् यद् अस्माकम् इम्मीडियेट् अस्ति, समीपे अस्ति, वयं कदाचित् तत् ज्ञातुं न शक्नुमः। इदानीं सम्भाषणशिबिरेष्वपि जनाः कदाचित् वदन्ति, संस्कृतशिबिरम् एतावत् समीपे अस्ति वा, तदहं न ज्ञातवान् एव, अहं न ज्ञातुं शक्तवान्, बहु वर्षेभ्यः अहम् अत्रैव वसामि, अहं न जानामि अत्रैव संस्कृतवर्गः चलति इति। अथवा यत् इमीडियेट् अस्ति, अस्माकं गृहे समीपे एव, इदानीन्तन फ्लाट् मध्ये न, सामान्यतया गृहेषु वर्धमानानि सस्यानि वयं न जानीमः, तत्र सस्येषु औषधानि भवन्ति। अस्माकम् आयुर्वेदशास्त्रे वदति, सामान्यतया भवतः यदि कोऽपि रोगः अस्ति तर्हि भवतः गृहे रोग निवारक औषधमपि भवति, समीपे एव कुत्रापि भवति। रोगः एकत्र औषधम् अन्यत्र इति अन्विष्य अस्माभिः ट्याब्लेट् स्वीकरणीयं नास्ति। रोगः यत्र अस्ति औषधमपि सामान्यतया तत्रैव भवति। किन्तु अहं न जानामि इति एक कारणं न भवितुमर्हति। तद् वयं कारणं न वदामः, अस्माभिः तत् कारणं तदेकम् एक्स्क्यूस् नास्ति। एतदहं न ज्ञातवान् इति एकं कारणं वयं वक्तुं न शक्नुमः। किमर्थम् एवं भवति इत्युक्ते अत्यन्तं समीपे अस्ति इति कारणेन एतद् आत्मस्वरूपमपि अपरोक्षम् अस्ति इति कारणेन वयं एतस्य अग्रेपि अस्याम् उपनिषदि पराञ्चिकानि व्यतृणत् स्वयंभूः इति सः वर्णयति। इन्द्रियाणि बहिः स्थापयित्वा ईश्वरः, न जानीमः तत्सर्वं द्रष्टुं समयः भवति वा, कालावधिः समाप्तः स्यात्। ईश्वरः अस्मान् वञ्चितवान्, एतानि इन्द्रियाणि बहिर्मुखानि कृत्वा ईश्वरः अस्मान् वञ्चितवान् इति अस्याम् उपनिषदि वदति। अतः तद् अपरोक्षम् अस्ति, साक्षात् अस्ति इत्यतः इदानीम् अत्र अस्ति तद् वस्तु। एतद् वस्तु श्वः किमपि कृत्वा प्राप्नोति इति न, इह अधुना यत् इदानीम् अस्माकम् अन्तः सत्स्वरूपतया सिद्धरूपेण भवति, तत्र इदानीमेव श्रवणसमये केचन बहु भाग्यशालिनः चेत् एकपार्श्वे श्रवणं भवति, अन्यपार्श्वे श्रवणसमये एव अयमहमस्मि इत्यपि प्रत्यभिज्ञां प्राप्नुवन्ति। सद्यो जात समाधि जात लहरीं आद्यां चिदानन्दजां सत्यार्थान्तर दृष्ट देशिक गिरा जाज्वल्यमानां धियम्। यहाँ देशिकः कृतसत्य दर्शनः अस्ति, तस्य देशिकस्य गिरा वाक्येन तत् श्रवण समये एव अयम् अहम् अस्मि इति एषा धीः कथमस्ति? जाज्वल्यमाना धीः, जाज्वल्यमानां धियं, प्रकाशमाना धीः, तं धियं सः प्राप्नोति इति वदति। कस्य हृदये इत्युक्ते यः शुश्रूषुः अस्ति, शुश्रूषोः हृदये श्रोतुम् इच्छा शुश्रूषा, शुश्रूषायुक्तस्य हृदये अयमहमस्मि इति प्रत्यभिज्ञारूपाम् एतां चिच्छक्तिरूपिणीं देवीं सः पश्यति। तया प्रत्यभिज्ञया सः वीतशोको भवति। तमक्रतुः पश्यति वीतशोकः। वीतः शोकः यस्मात्, यस्मात् शोकः गतः, यस्मात् दुःखं दूरं गतं। दुःखं
उपाधेः स्वभावः तत् दुःखं सः शोकः शरीरस्यैव अस्ति सः तत् लोकेट् कृतवान् चेत् तत् स्थानं दुःखरहित स्थानं सः यदि लोकेट् करोति यथा समुद्रस्य मध्ये द्वीपं द्वीपः इत्यस्य ऐलैंड इति वयं वदामः ऐलैंड जानाति सः द्वीपं यथा जानाति द्वीप इत्युक्ते कथं परितः समुद्रः मध्ये विद्यमानः सः जलेन अबाधितः तिष्ठति द्वीपः तथैव अस्माकम् अन्तः अपि एतदपि एक ऐलैंड एव yes na island asti the land where you can find the real I तादृशम् एकं land एकं स्थानम् एक भूमिः तसेव शक्ति उपासना संप्रदाये मणिद्वीपः इति मणिद्वीपे नीपोपवन इति सौन्दर्यलहर्यां वदति तादृशः मणिद्वीपः देवी मणिद्वीपे एव वसति चिन्तामणिद्वीपः चिन्तामणिगृहम् तत् हृदयस्थानम् उपाधिसम्बन्धरहितं तत् हृदयस्थानं तादृशं स्थानं एषः वीतशोकः अक्रतुः पश्यति एतत् सर्वं तस्य क्वालिफिकेशन् एतत् सर्वं द्रष्टव्यं चेत् यथा प्रीरिक्विसिट् अस्ति एकः आगत्य सर् सी वी रामन् समीपं पृष्टवान् मया भवतः छात्रत्वं शिष्यत्वं स्वीकरणीयं भवतः समीपे मया अध्ययनं करणीयम् इति भवान् किं पठितवान् इति सर् सी वी रामन् उक्तवान् अहं MSc केमिस्ट्री पठितवान् इति उक्तवान् तदा सः उक्तवान् मम समीपं पठनाय भवतः न्यूनातिन्यूनं फिजिक्स् मध्ये मास्टर् डिग्री आवश्यकम् तदा एव भवान् मम समीपं पठितुं शक्नोति इति यथा लोके सामान्यतया नियमाः सन्ति यथा डॉक्टरेट् करणीयं चेत् मास्टर् डिग्री अपेक्षितम् इति वदन्ति तद्वदेव एतत् अध्यात्मज्ञानं प्राप्तव्यं चेत् प्रीरिक्विसिट् अस्ति अक्रतुः वीतशोकः भवति सः अक्रतुः भवेत् उपरतः भवेत् उपरतिः स्यात् एवं तादृश उपरतियुक्तः एतत् हृदयस्थानं सः पश्यति एतदेव वयं वदामः प्रतिदिनं दह्रं विपापं परमेश्मभूतं यत्पुण्डरीकं पुरमध्यसग्स्थम् इति वदामः तस्य तत् कुत्र अस्ति पुरस्य मध्ये अस्ति पुरमध्ये संस्थम् अस्ति तत् दहरं हृदय दहरं विशोकः अस्ति शोकरहित शोकसम्पर्कस्य राहित्यं तस्य अस्ति तत्रापि दह्रं गहनं विशोकः तस्मिन् यदन्तस्तदुपासितव्यम् इति वयं प्रतिदिनं पूजायां वदामः तत्रापि दह्रं गगनं विशोकः तस्य मध्ये यदस्ति तदेव उपासनीयम् उपासनारूपेण तत् स्वरूपम् अयमहमस्मि इति साक्षात् विजानाति तत् वस्तु इदानीं मया प्राप्तम् इतः परं मया किं करणीयम् अग्रिमप्रश्नः मया व्यवहारः करणीयः वा गुहायाम् उपवेष्टव्यं वा भवान् गुहायाम् उपविशतु यत्किमपि करोतु तस्य स्वरूपस्य एतस्य उपाधेः कोऽपि सम्बन्धः नास्ति तत्त्वं यदा ज्ञातं तदनन्तरं भवान् चलन् भवति चेदपि तद् सर्वव्याप्तिरूपेण तिष्ठति भवान् व्यवहरन् अस्ति चेदपि सः सर्वत्र विद्यमानरूपेण तिष्ठति एव चलाचलनिकेतनः भवान् गच्छन् अस्ति चेदपि तद् सर्वव्यापी एव तत्स्वरूपम् अस्ति इति अग्रिमश्लोके 21तमे श्लोके वदति आसीनो दूरं व्रजति इति अग्रिमः श्लोकः आसीनो दूरं व्रजति शयानो याति सर्वतः
कष्टं मदामदं देवं मदन्यो ज्ञातुमर्हति आसीनो दूरं व्रजति शयानो याति सर्वतः कष्टं मदामदं देवं मदन्यो ज्ञातुमर्हति यमः वदति एतं श्लोकं पश्यामः चेत् यमः किञ्चित् अभिमानेन वदति इव भासेत कदाचित् मदन्यः कः एतद् विज्ञातुमर्हति सः इव ह्यः यः एतेन क्रमेण पश्यति सः एव ज्ञातुमर्हति तादृशं तं देवं मदन्यः इत्युक्ते मृत्योः अन्यः इत्युक्ते एतत् ज्ञातव्यं चेत् स्वयं भवता अविद्यमानेन भवितव्यम् भवान् अविद्यमानः भूत्वा एव एतत् तत्त्वं ज्ञातुं शक्नोति स एव मृत्युः मृत्युः कः यः स्वयम् अविद्यमानः अस्ति अभिमानः निश्शेषतया यस्य गतः सः एव मृत्युः अस्ति अतः यत्र मृत्युः अस्ति तत्रैव अमृतत्वम् अपि अस्ति यत्र दुःखम् अस्ति तत्रैव शोकः अस्ति यत्र ज्ञानम् अस्ति तत्रैव अज्ञानमपि भवति यत्र अभिमानस्य मृत्युः भवति तत्रैव आत्मनः प्रकाशः अपि भवति अतः मदन्यो ज्ञातुमर्हति शरीरादि अभिमानरहितं शरीरात् व्यतिरिक्तं वस्तु सः शरीरादिषु जानाति एषेव विनोदः कुत्र जानाति शरीरादिषु जानाति एतद् वस्तु कीदृशं शरीरात् व्यतिरिक्तम् अस्ति शरीरादि अभिमानं विना विद्यमानं वस्तु किन्तु कुत्र ज्ञातव्यं शरीरादिषु एव ज्ञातव्यम् आत्मसाक्षात्कारः कः इत्युक्ते साक्षात्कारेण सहैव तस्य देहादीनि सर्वाणि अपि दग्धानि भवन्ति अशरीरम् अग्रिमश्लोके तदेव वर्णयति आत्मानं शरीरं विना शरीरस्य अन्तः सः साक्षात्करोति अस्माकं दृष्ट्या सः शरीरे अस्ति अस्माकं दृष्ट्या सः देहः अस्ति देहस्थः भूत्वा देहस्य सम्बन्धं विनापि देहं विनापि विदेह रूपेण विदेही अदेव वैदेही इति वदति जनकस्य नाम विदेहः विदेह रूपेण अस्ति तस्य दृष्ट्या तु आकाशः एव तस्य शरीरं निस्सीम अखण्ड पूर्णत्वे एव तस्य स्थितिः इति विना परव्योम्नि विद्यमानः सः अल्पे अस्मिन् उपाधौ बद्धः इव भवति आभाति केवलं प्रतिभासः तस्मिन् आत्मनि ज्ञाते एव एषः शरीररहितः भवति एतत् इदानीं वदन्ति विदेह मुक्तिः इति अस्ति इति कश्चन वादः अस्ति वेदान्ते केचन वादाः सन्ति लेश अविद्यावादः इति वदति जीवन्मुक्ति स्थितिः प्राप्ता चेदपि तस्य ज्ञानिनः अविद्या पूर्णतया न गता अविद्या लेशः तेषां भवति एव इति एतस्य वादस्य अनुसारं भवति तत्कारणेन वस्तुतः तत्कारणेन तेषां कोऽपि दोषः न जातः अविद्यालेशकारणेन व्यवहारसमये अस्य काम क्रोध इत्यादयः तस्य प्रारब्धानुसारम् अन्ये जनाः द्रष्टुं शक्नुवन्ति वदन्ति खलु एषः ज्ञानी इति वदति किन्तु एषः अपि वयमिव एवमेव अस्ति इति वदन्ति तस्य प्रारब्ध उपाधि दोषं वयमेव पश्यामः सः तु निजरूपतुष्टः एव अस्ति सः न जानाति तस्य शरीरमपि सामान्यानां लौकिकानां जनानां शरीरम् इव व्यवहरति चेदपि सः अखण्डरूपः जातः इत्यतः सः न जानाति किन्तु अस्माकं कृते ये पश्यन्ति तेषां कृते किम् एक्स्प्लनेशन् वदन्ति इत्युक्ते अवगमनाय जीवन्मुक्तस्य अविद्यालेशः अस्ति सः अविद्यालेशः मुक्तेः बाधायै तु न भवति व्यवहारे तु दोषः दृश्येत
इति वदन्ति। एते सर्वे वादाः। अनन्तरं विदेहमुक्तिः, तस्य शरीरत्यागस्य अनन्तरम् अप्पिल् उप्पु पोल् इति वदन्ति किल, जले लवणं सम्मिश्रितम् इव भवति, सः अपि एवं लयं प्राप्नोति इति एकः वादः। एवम् अन्ये वादः, शरीरस्थः एव ज्ञानं प्राप्नोति चेत् सः सद्यो मुक्तः भविष्यति। एवं बहुविधाः वादाः, सद्यो मुक्तः, विदेहमुक्तः। एषः मन्त्रः किं वदति? एते सर्ववादाः, किन्तु एषः मन्त्रः किं वदति इत्युक्ते शरीरस्थः भूत्वा तदेवास्य वास्तवं स्वरूपं यत् अशरीरत्वं नाम, अशरीरत्वम् इति वस्तुतया आत्मनः स्वरूपम्। अग्रिमश्लोकः एतस्मिन् विषये एव अस्ति, अतः एषः सूक्ष्मः विषयः अस्ति। अत्र मम कथने मम धर्मः मम आनन्दः अस्ति इति कारणेन अहं वदामि। मन्दं मन्दम् अन्येषां सर्वेषामपि अत्र ग्रहणं भवेत् इति अहं चिन्तयामि। अत्र बहवः सम्यक् एतद् विचारं सर्वं कृतवन्तः, ज्ञातवन्तः अपि जनाः स्युः, किन्तु एतादृश विषयेषु उपनिषदाम् अध्ययने काठिन्यमपि किञ्चित् तत्रैव अस्ति, प्रौढत्वमपि एतेन कारणेन एव अस्ति। अतः एतद् मन्दं मन्दं वयं शृणुमः, श्रवणेनापि भद्रमेव एतद् भवति, किन्तु एतस्य ग्रहणम् अवगमनं सर्वमपि कालक्रमेण एव भवति। अतः अग्रिमश्लोके एतस्य अशरीरस्य आत्मनः स्वरूपस्य वर्णनं सः करोति। 22तमः श्लोकः। अशरीरं शरीरेषु अनवस्थेषु अवस्थितं महान्तं विभुमात्मानं मत्वा धीरो न शोचति। अशरीरं शरीरेषु अनवस्थेष्वस्थितं महान्तं विभुमात्मानं मत्वा धीरो न शोचति। ये एतस्य आंग्ल कमेंटेटर्स लिखितवन्तः बहुत्र बहु दोषान् कृतवन्तः। एतदेव आंग्ल भाषया एतेषां विचाराणां पठनस्य कष्टं तदेव। संस्कृतेन किमर्थं वयम् ओरिजिनल पठामः, भाष्यं यदा पठामः तस्य रसः इतस्ततः न गच्छति, तस्य साक्षात् ग्रहणं वयं कर्तुं शक्नुमः। वयं यथा वदामः अस्माकं लक्ष्यं सम्भाषणात् शास्त्र अधिगमन पर्यन्तं गच्छतु, तदर्थं वयं संस्कृतेन एतस्य सर्वस्य ओरिजिनल वयं पठितुं प्रयत्नं कुर्मः, तदा एतस्य वास्तविकतां वयं ज्ञातुं शक्नुमः। नो चेत् एतादृश फ्ला सर्वं यदा भवति, वयं एतेषां कमेण्ट्री यदा वयं पश्यामः तत्र बहुविधानि स्खलनानि सन्ति। अस्य अर्थं कथं कृतवन्तः, तत्र किञ्चित् दोषमपि कृतवन्तः। अशरीरं शरीरेषु अनवस्थेषु अवस्थितं महान्तं विभुम् आत्मानं मत्वा धीरः न शोचति। एषः आत्मा स्वयं अशरीरी एव अस्ति, तस्य आत्मनः शरीरमेव नास्ति, कदापि तस्य शरीर संपर्कः एव नास्ति। शरीरं कथमस्ति इत्युक्ते अनवस्थं, शरीरेषु अनवस्थेषु शरीरेषु अवस्थितम्। अनवस्थम् अवस्थम् अवस्था इति वदामः, तमिळ् मध्ये वदामः किल अवस्था इति। तमिळ् अवस्था इव अत्र किमपि सत्ता नास्ति। शरीरं कथमस्ति, अद्य भवति श्वः न भवति, कोऽपि दोषः तत्र भवत्येव। शरीरे भवति अथवा मनसि भवति। शरीरेषु इति कथं वदति, शरीरादिषु इति वयं स्वीकुर्मः। मनः अहङ्कारः, अद्य मनः एकाग्रतया भवति, श्वः मनः एवं न तिष्ठति। शरीरमपि अस्थिरमस्ति, अद्य श्वः कदापि किमपि सम्भवेत्, रोगः भवेत्। अथवा वयं पश्यामः एक लघुवृष्टिः भवति चेत् सद्यो जाताः बहवः प्राणिनः भवन्ति। एकं मलिनं वस्तु अस्ति चेदपि तस्मात् मालिन्यादपि कदाचित् लघु लघु प्राणिनः, लघु लघु जीविनः शरीरयुक्ता, तस्य शरीरमस्ति, तस्य अवयवाः सन्ति, पाद हस्त कर्ण सर्वमपि अस्ति। एवं प्रकृतौ पश्यामः चेदपि बहून् प्राणिनः वयं द्रष्टुं शक्नुमः। एवं बहूनि शरीराणि, यथा अग्नेः स्फुलिङ्गानि भवन्ति,
अर्चिषः स्फुलिङ्गानि भवन्ति। एवम् अखण्डचित्ततः अनेके जीवाः जायमानाः सन्ति। अशरीरः तस्य भाष्ये वदति स्वेन रूपेण आकाशकल्पः आत्मा निरुपाधिकेन उपाधिरहितरूपेण मिथ्याभिमानकृतं तु सशरीरत्वं सशरीरत्वं तु मिथ्याभिमानकृतं। भाष्यं पश्यति चेत् कियत् ललितमस्ति, कियत् सरलमस्ति। किञ्चित् संस्कृतं वयं एतस्मिन् अस्माकं भाष्ये व्यापारयामः चेत् भाष्याध्ययने अस्माकं तस्य अवगमनस्य रसः अनुभूयते। कथं भाष्यकारः सरलया भाषया एतस्य व्याख्यानं कृतवान्। अतः केचन पृच्छन्ति शरीराभिमानः निष्कासनीयः नास्ति वा इत्युक्ते वस्तुतया अस्य उत्तरं किं? ज्ञानं स्पष्टं कुर्मः चेत् ज्ञायते यद् अस्माकं स्वरूपे शरीरमेव नास्ति। अभिमानस्य स्वरूपं वयं सम्यक् अन्विष्य पश्यामः चेत् वयं ज्ञातुं शक्नुमः एतस्य अभिमानस्य सत्ता एव नास्ति। आत्मनः स्वरूपमेव अवशिष्टं भवति। तत्र शरीरबोधः निष्कासनीयः इति किमपि नास्ति। केचन जनाः किं चिन्तयन्ति इत्युक्ते ज्ञानी इत्युक्ते सः कथं स्यात् इत्युक्ते जडभरतः इव स्यात्, तदा एव सः ज्ञानी। विद्यारण्यस्वामी वदति भवान् किमर्थं जडभरतं स्वीकरोति? जडभरतं स्वीकरोति, जनकादयः बहवः जनाः सन्ति, अन्ये बहवः सन्ति। एकः पृष्टवान् किं भवन्तः ज्ञानं ज्ञानम् इति वदन्ति, जडभरतः इव भवितुं शक्नोति वा? तदा एका माता पृष्टवती भवान् भक्ति एव श्रेष्ठा, भक्ति एव प्रधाना इति वदति, भवान् चैतन्यः इव जीवित्वा प्रदर्शयतु, मीराबाई इव जीवित्वा दर्शयतु, अन्य भक्त तुकारामः इव जीवित्वा दर्शयतु, अस्माकं कृते केवलं भक्तिः एव इति सर्वं वदति। भक्तिः ज्ञानम् इत्यादिकं सर्वं सम्भाषणार्थं भक्ति ज्ञानम् इति विना एतद् उभयमपि समानमेव। केषाञ्चित् भक्तिसंस्कारः भवति, केषाञ्चित् ज्ञानसंस्कारः भवति। एतत् संस्कारयुक्ताः भक्तिः इति वदन्ति, तत् संस्कारयुक्ताः ज्ञानम् इति वदन्ति। अनुभूतिमण्डले यदि भेदः भवति तर्हि तत् सत्यं कथं भवति? तद् असत्यमेव भवति खलु। अतः जडभरतस्य वस्तुतः जडभरतस्य विषये विचारं वयं कुर्मः चेत् सः लोकभयकारणेन एवं कृतवान्, सः व्यवहारभयकारणेन एवं गच्छन् आसीत्। तत्त्वज्ञानिनः तु एवमेव आसन्। जनकः इवापि आसन्नेव खलु जनाः। बहून् व्यवहारान् कृतवन्तः, बहूनां व्यवहाराणां मध्ये ते ज्ञानिनः आसन्। बहूनि लोककार्याणि ते कृतवन्तः, महामहाकार्याणि ते साधितवन्तः। एकः रमणभगवतः समीपं एकं प्रश्नं पृष्टवान्। वयं कश्चित् जनान् दृष्ट्वा ये बहु कार्याणि साधितवन्तः, महामहाकार्याणि कृतवन्तः, तान् दृष्ट्वा ज्ञानिनः इति वदामः। कथं तान् दृष्ट्वा वयं ज्ञानिनः इति वक्तुं शक्नुमः इति सः पृष्टवान्। तस्य प्रश्नस्य एतदस्ति तात्पर्यं, यदा रमणभगवान् व्यवहारमेव विना कौबीनं धृत्वा निस्सङ्गरूपेण असङ्गरूपेण सर्वसङ्गपरित्यागं कृत्वा उपविशति, एवम् उपविशति चेदेव ज्ञानी इति विचारं कृत्वा सः एतं प्रश्नं कृतवान्। इत्युक्ते लोके व्यवहारादिकं कुर्वन्, सर्वाणि धर्मकार्याणि कुर्वन्, बहुषु विषयेषु प्रवर्तनादिकं कुर्वन्नेव ज्ञानिनः भवितुम् अर्हन्ति वा इति अभिप्रायं मनसि निधाय एव सः प्रश्नं करोति। सामान्यतया रमणभगवतः उत्तरकथनशैली मौनमेव भवति। प्रश्नानाम् उत्तरं सः न वदति, अथवा कदाचित् सः आम् इत्यपि वदेत् अथवा सम्यक् इति किमपि वदेत्। किन्तु भगवान् किम् उत्तरं दत्तवान् इत्युक्ते, किम् उत्तरं ददाति इत्युक्ते, ज्ञानी इत्युक्ते सः किमपि न कुर्यात् इति भवन्तं कः उक्तवान्? ज्ञानी इत्युक्ते सः व्यवहारादिकं न कुर्यात् इत्युक्ते आदिशङ्कराचार्यः, स्वामी विवेकानन्दः, एते सर्वे बहुविध प्रवर्तनानि कृतवन्तः। ते सर्वे अज्ञानिनः स्युः।
तदमात्रम् उक्त्वा रमण भगवान् न स्थगितवान्। सः उक्तवान् ईश्वरः अस्ति खलु, सः महान् अज्ञानी भविष्यति। यतः यस्मात् एतानि सर्वाणि कार्याणि चलन्ति तर्हि तस्मिन् ईश्वरे अस्माभिः अज्ञानदोषस्य आरोपणं करणीयं भविष्यति। अतः ज्ञानस्य कर्मणां च सम्बन्धः एव नास्ति, उपाधिधर्मस्य वैचित्र्यमस्ति, तेषां ज्ञानिनां प्रारब्धस्य वैचित्र्यमस्ति। एकस्य प्रारब्धम् इव न भवति अन्यस्य प्रारब्धम्, एकस्य कर्म इव न। ज्ञानिषु अपि पश्यामः चेत् विविधजनाः, विविधाः भक्ताः, ज्ञानिनः। एकैकः रामकृष्णः एकरीत्या आसीत्, रमण भगवान् अन्यरीत्या आसीत्। एकैकस्य रीतिं पश्यामः, व्यवहारं पश्यामः, एकैकस्य प्रारब्धं पश्यामः, भिन्न भिन्न रीत्या। तेषु सर्वेषु समानतया एकमेव आसीत्, किं यूनिक्, किम् असमानता। एकः ज्ञानी इव अन्यः एकः ज्ञानी भवितुं न अर्हति, एकः इव न भवति अपरः, एकत्रैव आसीत् किन्तु समानतया न भवन्ति, सर्वे भिन्न भिन्नाः आसन्। तदेव वैचित्र्यम्, उपाधि वैचित्र्य कारणेन, प्रारब्ध वैचित्र्य कारणेन भेदः भवति। किन्तु यः विचारं करोति तस्य मनसि कदापि एतस्मिन् विषये सम्भ्रमः न भवति। रमण भगवन्तं कदाचिदेव आगत्य पृच्छन्ति, भवन्तं ज्ञानी इति वदति, भवान् एतत् सर्वं कार्यं कुर्वन्नेव अस्ति खलु। सः पश्यति चेत् कदाचित् तत्र आश्रमे उपविश्य किमपि कार्यं करोति, अथवा पाकशालायां गत्वा पाके साहाय्यं करोति। इत्युक्ते सः वदति, मया किं करणीयम्? एते सर्वे एव मां दृष्ट्वा ज्ञानी इति वदन्ति, मया भगवान् इति वदन्ति, मया किं करणीयम्? वयं पश्यामः चेत् एतादृशाः ये ज्ञानिनः आसन् तेषाम् एकं प्रारब्धम् इत्युक्ते सामान्यजनाः अपि आगत्य एतेषाम् उपरि किमपि किमपि आरोपणं कुर्वन्ति। काञ्ची परमाचार्यः, रमण भगवान् इत्येतेषां जीवनं पश्यामः चेत् वस्तुतया ते सम्यक् स्वं गोपितवन्तः, सम्यक् गोपनं कृतवन्तः। एकः रमणाश्रमे रमणमहर्षिं द्रष्टुम् आगतः। रमणमहर्षि तत्र आसीत्, तं दृष्ट्वा महर्षि कुत्र इति पृष्टवान्। तदा रमण भगवान् उक्तं सः आगमिष्यति, महर्षि आगमिष्यति इति। तदा कश्चन आश्रमस्य अटेण्डेण्ट् स्नानं सर्वं कृत्वा, उन्नतकायः स्नानं कृत्वा, भस्म धृत्वा, दण्डादिधरणं कृत्वा, कौपीनधारी भूत्वा सः आगतवान्। महर्षि आगतः, सः विचिन्त्य यः आगतः भक्तः तस्य साक्षात् दण्डवत् प्रणामं कृत्वा महर्षेः नमस्कारं कृतवान्। सः उक्तवान्, मां किमर्थं नमस्करोति, महर्षि अत्र अस्ति। सः चकितः जातः। सः पृष्टवान्, भवान् किमर्थं न उक्तवान् अहमेव महर्षि इति? तदा रमण भगवान् पृष्टवान्, किं मम ललाटे मया एकं फलकं धरणीयं वा? अहमेव महर्षिः अस्मि इति मया फलकं धृत्वा अटनं करणीयं वा? मम दृष्ट्या अत्र विद्यमानाः सर्वे महर्षयः एव, अहं मात्रं महर्षिः इति न, सर्वे महर्षयः एव। ते तादृशाः आसन् जनाः। किन्तु अस्माकं सामान्याः जनाः यदि आगत्य नमस्कारं कुर्वन्ति तर्हि महापुरुषैः तेषां सर्वाणि वाक्यानि श्रोतव्यानि। पब्लिक् जनाः इत्युक्ते तेषां हस्ते एकं मापनं भवति, तद् अनुकूलतया नास्ति चेत् किमपि वक्तुं शक्यते, किमपि क्रिटिसैस् कर्तुं शक्यते। ते यत्किमपि मास्तु इति उपविशन्ति, तदापि तादृशान् दृष्ट्वा एते किमपि किमपि वदन्ति। इदानीं अत्र योगी आदित्यनाथ महोदयः उत्तरप्रदेशस्य मुख्यमन्त्री अस्ति। तम् आस्पदं कृत्वा एकः पत्रकारगोष्ठ्याम् एकं महापुरुषं पृष्टवान्, एकः सन्यासी मुख्यमन्त्री भूत्वा राज्यभरणं कर्तुं शक्नोति वा इति प्रश्नः। एकः सन्यासी कथं मुख्यमन्त्री भवितुं शक्नोति? तदा सः सम्यक् उत्तरं दत्तवान्, भवान् तस्मिन् स्थाने तं सन्यासी इति किमर्थं पश्यति? कोऽपि वदति वा अमुकः जनः, विवाहितः जनः मुख्यमन्त्री अभवत् इति कोऽपि वदति वा? अथवा तादृशाय सन्यासिने किमपि प्रिविलेज् अस्ति वा? यः कोऽपि सन्यासी गच्छति चेत् ट्रैन् मध्ये निःशुल्कयात्रा भवति वा? तेन चिटिका करणीया, अथवा लैसेन्स् विना सः वाहनं चालयितुं शक्नोति वा? अथवा अन्यत् किमपि तस्य कृते विशेषता नास्ति, तर्हि किमर्थं भवान् तं मुख्यमन्त्री इति पश्यति?
अथवा सः अन्यदेकम् उदाहरणमपि दत्तवान्। चिन्तयतु, एकः मद्यं पिबति, तादृशः जनः मुख्यमन्त्री जातः इति चिन्तयतु। तर्हि भवान् किं वदति? एषः अन्येषु सर्वेषु जनेषु मद्यपानम् आरोपयेत् इति भवान् आक्षिपति वा? इदानीं वस्तुतः आरोपं कुर्वन्तः सन्ति चेदपि वयं केऽपि विरोधं न कुर्मः, केऽपि भवन्तः विरोधं न वदन्ति। यदि प्राणायामपरः ध्यानपरः कश्चन जनः मुख्यमन्त्री भवति चेत् सः अन्येषु तद् पुरस्कर्तुं शक्नोति, एतद् उत्तमम् इति वक्तुं शक्नोति। स्वीकरोति वा न स्वीकरोति इति जनानां विषयः। जनाः यत्किमपि वदन्तु, मुखम् अस्ति, जिह्वा अस्ति इति कारणेन यत्किमपि वक्तुं शक्नोति। सः रमणभगवान् एकत्र मौनम् उपविष्टवान्, कमपि व्यवहारं विना उपविष्टवान् चेदपि जनाः क्रिटिसैस् कुर्वन्ति, किमपि किमपि वदन्ति। सामान्यानां विषये किं वक्तव्यं? यस्य आश्रमादिकम् अस्ति तथापि सः कमपि व्यवहारं न करोति, तं दृष्ट्वा एव जनाः किमपि किमपि वदन्ति स्म। पट्टिनत्तार् विषये वदति, यः कोटिकोटिरूप्यकाणि त्यक्त्वा क्षणे एकस्य वृक्षस्य अधः एकं प्रोञ्छं धृत्वा सः गत्वा मस्तके हस्तं स्थापयित्वा शयानः आसीत्। तदा तेन मार्गेण महिलाद्वयं गच्छति स्म। प्रथमा स्त्री वदति, पश्यतु तिरुवन्काडु चेट्टियार् महाधनिकः कोटीश्वरः सर्वं परित्यज्य वृक्षस्य अधः शयानः अस्ति, पश्यतु तस्य त्यागम्। अपरा उक्तवती, त्यागः सर्वं सम्यक् एव, सर्वं त्यक्त्वा आगतवान्, अहं सन्यासी जातः इति सर्वं वदति, तथापि उपाधानरूपेण हस्तं स्थापयितुम् इच्छति सः। हस्तः आवश्यकः अस्ति, तस्य सुखम् इतोपि न गतम् इति सा एक कमेण्ट् उक्तवती। एतत् सर्वं शृण्वन् आसीत् पट्टिनत्तार्। सः चिन्तितवान्, एषः उपदेशः साक्षात् देव्याः उपदेशः एव इति। त्यागबुद्ध्या सः किं कृतवान् इत्युक्ते स्वस्य हस्तं निष्कास्य शयनं कृतवान्। प्रत्यागमनसमये पुनः महिलाद्वयमपि पश्यति। प्रथमा महिला उक्तवती, पश्यतु तस्य त्यागः इदानीं पूर्णः जातः, सः हस्तं निष्कासितवान्। तदा पुनः द्वितीया स्त्री उक्तवती, सर्वं त्यागः सर्वं सम्यक् एव, किन्तु लोकजनाः किं वदन्ति इति श्रोतुम् एतेषां महान् उत्साहः। अन्ये किं वदन्ति, एते किं वदन्ति, मम विषये एते किं वदन्ति इति श्रोतुम् इतोपि तस्य अभिमानः न गतः इति पश्यतु इति उक्तवती। अतः न सर्वलोकहितकरः उपायः विद्यते, किन्तु वयं कस्य विषये वदामः, किं वदामः, वयं कुत्र स्मः इति चिन्तनम् अकृत्वा जिह्वा अस्ति इति कारणेन सर्वं वक्तुं न शक्यते। रामकृष्णमठस्य एकः सन्यासी उक्तवान्, एकः कश्चित्, भवतः सर्वेषां सन्यासिनां जीवनं कथमस्ति, मठे सन्ति, भवतां सर्वेषां सर्वविधा व्यवस्था अस्ति, भोजनं समये लभ्यते, अस्माकं जीवनमेव बहु कठिनं, वयं गृहस्थाः बहु कष्टम् अनुभवामः। तदा सः सन्यासी एकमेव उत्तरं दत्तवान्, पश्यतु भवान् यद् वदति समये भोजनं लभ्यते, घण्टानादः भवति चेत् भोजनं भवति इति सर्वम् अस्ति, किन्तु अस्माकं कृते हेड्क्वार्टर्स् तः एकं समपत्रम् आगच्छति चेत्, पोस्ट् कार्ड् यु आर् ट्रान्स्फर्ड् इति आगच्छति चेत् अस्माकं हस्ते विद्यमानम् एकं स्यूतं गृहीत्वा अस्माभिः गन्तव्यमेव। भवान् एवं गन्तुं शक्नोति वा कुत्रापि? भवान् गच्छतु इति वदति चेत् भवान् कुत्रापि गच्छति वा? भवतः स्थानं गृहं सर्वं त्यक्त्वा भवान् न गन्तुं शक्नोति। अहम् एकदिनं सङ्घस्य कार्यालये एतद् एकम् अंशम् उक्त्वा अद्य विरमामि। सङ्घकार्यालये बहु वर्षेभ्यः पूर्वं, 20 वर्षेभ्यः पूर्वं सङ्घस्य कार्यालयः चेत्पेट् मध्ये आसीत्, तत्र आसम्। तत्र एकदिनम् एकः ज्येष्ठः स्थानीयकार्यकर्ता आगत्य तत्र आगतवान्। तत्र शिवरामजी इति सङ्घस्य ज्येष्ठः प्रचारकः, 60 वर्षेभ्यः प्रचारकः, तदानीमेव 80 वर्षीय आसीत्। तत्र अन्ये केचन प्रचारकाः इत्युक्ते ये पूर्णसमयं सङ्घकार्यं, राष्ट्रीय स्वयंसेवक सङ्घस्य कार्यं कुर्वन्ति, तेषां नाम प्रचारकः, पूर्णसमयप्रवर्तकाः। यथा वयं पूर्णकालिकाः इति वदामः, तथा सङ्घे प्रचारकः इति वदन्ति। केचन कार्यालये प्रचारकाः आसन्। तान् प्रदर्शयन् एषः ज्येष्ठः स्थानीयकार्यकर्ता मित्रम् आनीतवान्। मित्रस्य समीपम् अहमपि तत्र आसम्, वदन् आसीत्, एते सर्वे सङ्घप्रचारकाः,
संघः एतान् सर्वान् पोषयति, एते समाजेन पोषिताः, वयमेव एतान् सर्वान् परिपालयामः, तेषाम् आयव्ययादिकं गमनागमन आयव्ययादिकं वयमेव दद्मः, वयं तु सर्वे सेवाभावनया कार्यं कुर्मः, वयं सर्वे धनम् अस्वीकृत्य कार्यं कुर्मः इति उक्त्वा सः स्थगितवान्, सः ज्येष्ठः कार्यकर्ता। तदा तस्य मित्रस्य गमनानन्तरं शिवरामजी तं वैयक्तिकम् आहूय उक्तवान्, पश्यतु भवान् कया भावनया एतद् उक्तवान् इति अहं न जानामि, किन्तु भवतः पुत्रद्वयमस्ति, द्वौ पुत्रौ स्तः, द्वौ अपि किं कुरुतः, समाजकार्यं कुरुतः वा? द्वौ अपि उत्तम उद्योगे स्तः, उत्तमतया धनसम्पादनं कुर्वन्तौ स्तः, कुत्रापि समाजकार्यार्थं बहिरागच्छतः वा? भवान् प्रचारकाणां पूर्णकालिकानां विषये टिप्पणीं करोति, एतत् न उचितम् इति सः बोधितवान्। कदाचित् अस्माकमपि एवं भवति, वयं तु सर्वे पूर्णसमयं दत्त्वा कार्यं कुर्मः इत्यपि भावः कार्यकर्तृषु भवति, किन्तु तत्र अस्माभिः अवधानं करणीयं। तत्र कदाचित् अस्माकम् अन्तः एषः भावः आगमिष्यति, कार्यकरणे एतत् सर्वं सम्यक् विचारणीयं, नो चेत् वयमपि अहङ्कारे पतामः। अतः एतादृशविषयेषु स्वरूपस्य ज्ञानम् इति यदस्ति तद् बहु मुख्यम् एकं कार्यमस्ति। केरळे 100 वर्षेभ्यः पूर्वम् एकः सन्यासी अस्ति, नित्यानन्दः इति तस्य नाम। 100 वर्षेभ्यः पूर्वं सः भिक्षाटनं करोति स्म। तदा एकः यजमानः तम् आहूय एतं दृष्टवान्, सम्यक् आरोग्ययुक्तः एव अस्ति एषः, तम् उक्तवान्, अत्र भवान् किमर्थम् आगतः इति पृष्टवान्। सः उक्तवान्, अहं भिक्षाटनार्थम् आगतः, किञ्चित् भिक्षाम् इच्छामि। तदा सः उक्तवान्, अत्र काष्ठानि सन्ति, तानि काष्ठानि सम्यक् कर्तयित्वा स्थापयतु इति उक्तवान्। सः अपि काष्ठानि सम्यक् कर्तितवान्, बहु क्रमेण सर्वं स्थापितवान्, बन्धनं कृत्वा अतिसुन्दरतया स्थापयित्वा गतवान्। एषः यजमानः पश्यति, तस्य मनसि दुःखम्, अहम् एतम् उपयुज्य कार्यं कारितवान्, धनमपि न दत्तवान्, भोजनमपि आहूय आगच्छतु, एतस्य भृतिं भवान् स्वीकरोतु। भृतिः इत्युक्ते कूलि स्वीकरोतु, कूलि स्वीकरोतु इति सः। तदा सः नित्यानन्दः उक्तवान्, पश्यतु भवतां सर्वेषाम् एकः लोकनियमः अस्ति। कः नियमः? भृतिं ददाति, कदा कार्यं करोति चेत् भृतिं ददाति। वयं सन्यासिनः, अस्माकम् एकः नियमः अस्ति, वयं यत्र कार्यं कुर्मः तत्र वयं भोजनं न स्वीकुर्मः, वयं यत्र भोजनं कुर्मः तत्र वयं कार्यं न कुर्मः इति उक्त्वा सः ततः गतवान्। चन्द्रशेखरभारती स्वामिनः अपि उक्तवन्तः, एवं लोकवासना एषा। लोकस्य वासना का इत्युक्ते सर्वे अस्मान् इच्छेयुः, सर्वे अस्मान् प्रशंसेयुः इति इच्छामः, कदापि तादृश एक अवसरः न भविष्यति। सर्वथा स्वहितम् आचरणीयम्। किं करिष्यति जनोऽयं बहुजल्पवान्। अतः भवता करणीयं, सर्वथा यत् हितं चिन्तयति तद् भवता आचरणीयम्। यद् भवान् उत्तमम् इति चिन्तयति तत् नेत्रं निमील्य करणीयं। सः किं वदति, एषः किं वदति इति अस्ति चेत् एषा वासना, महान् प्रतिबन्धः एषः अस्मभ्यं। वयं चिन्तयामः, तस्य सर्टिफिकेट् मिलति वा, एतस्य सर्टिफिकेट् मिलति वा इति पश्यन् अस्ति चेत् कदा स्वस्थतया जीवति। अतः सर्वथा स्वहितम् आचरणीयम्। अतः अत्र तु स्वस्थता नाम का? स्वरूपज्ञानप्राप्तिः एव स्वस्थता। तस्य आत्मनः स्वरूपम् अस्मिन् श्लोके सः वर्णयति। स्वरूपेण आकाशकल्पः अयम् आत्मा, अशरीरं शरीरेषु अनवस्थेषु अवस्थितं महान्तं विभुम् आत्मानं मत्वा धीरो न शोचति इति अस्य श्लोकस्य इतोपि किञ्चित् वयं विस्तरेण अग्रिमवर्गे वयम् एतस्य विस्तारम् अग्रिमश्लोके अग्रिमवर्गे वयं कुर्मः। अत्र वयं अद्य स्थगयामः। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ तत्सत्।
श्रीरामकृष्णार्पणमस्तु।